श्री गुरुभ्यो नमः। हरि ओम। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामव्यत्र्यवतो। सर्वं वेदात् प्रसिध्यते उक्तिरेषा तथ्यमिदं पोषयते यत् समग्रं शास्त्रं बीजरूपेण अंकुररूपेण वेदराशावेव निहितं वर्तते। वेदाः भारतीयज्ञानपरम्परायाः सर्वस्वभूताः सन्ति। महर्षि पतञ्जलि मुनिः साङ्गम् अकारणं वेदानाम् अध्ययनं निर्दिशति। ब्राह्मणेन निष्कारणो धर्मो षडङ्गो वेदोऽध्ययो ज्ञेयश्च इति। एवमेव स्वाध्यायो अध्येतव्यः इत्येष अध्ययनविधिरपि। साङ्गं स्वशाखानुगुणं स्वस्वशाखायाः अध्ययनं विधत्ते। शिल्पा त्रिपाठी नामाहं ऋग्वेदशाकलशाखायाः वेदपाठिनी अस्मि। अहं ऋग्वेद दशममण्डलस्य 39-शततमस्य नासदीय इत्याख्यस्य सूक्तस्य दार्शनिकं विवेचनं भवतां समक्षं साररूपेण प्रस्तौमि। वेदाः भारतीयवाङ्मयस्य शेवधिः वर्तते। ते मन्त्रदृष्टॄणां ऋषीणां प्रातिभज्ञानस्य अन्यतमाः उपलब्धयः सन्ति। अस्मदृषीणां पूर्वजानाम् अनन्तज्ञानराशेः दुर्लभसञ्चयाः सन्ति। वैदिकदेवतानां स्तुतिभिः सह ऋग्वेदे लौकिकधार्मिकविषयसम्बद्धानि आध्यात्मिकदृशा च महत्त्वपूर्णानि नैकानि सूक्तानि सन्ति। एषु आध्यात्मिकसूक्तानि दिव्यज्ञानेन ओतप्रोतानि सन्ति। एतानि दार्शनिकसूक्तरूपेणापि ज्ञायन्ते। ऋग्वेदस्य दार्शनिकसूक्तेषु हिरण्यगर्भसूक्तं, पुरुषसूक्तं, वाक्सूक्तं, नासदीयसूक्तम् अति प्रसिद्धं वर्तते। एतानि ऋग्वेदीयसूक्तानि स्वीयदार्शनिकगभीरतया एवं च प्रातिभानुभूत्या विशेषेण महिमामण्डितानि सन्ति। सूक्तेषु ऋषीणां ज्ञानगभीरता तथा च सर्वथा अभिनवकल्पना परिलक्ष्यते। समेषु दार्शनिकसूक्तेषु नासदीयसूक्तं स्वविशिष्टं माहात्म्यं स्थापयति। ऋग्वेदीयदार्शनिकसूक्तेषु एतत् सर्वाधिकं प्रख्यातं वर्तते। सृष्ट्युत्पत्तिसम्बन्धिसूक्तेषु एतत् अतिगभीरचिन्तनसरणेः द्योतकं वर्तते। सूक्तस्यास्य ऋषिः वर्तते परमेष्ठी प्रजापतिः। छन्दः त्रिष्टुप् वर्तते। सूक्तस्य नामकरणम् अस्य प्रथममन्त्रान्तर्गतस्य नासत् पदम् आधारीकृत्य कृतं वर्तते। मतौ छः सूक्तसाम्नोः। पाणिनिमुनिः अस्मिन् सूत्रे कथयति मत्वर्थे सूक्ते सामनि चाविधे प्रातिपदिकमात्रा छः प्रत्ययः भवति। नासत् शब्दः अस्ति अस्मिन्निति नासदीयं सूक्तं। नासत् शब्देन छः प्रत्ययः। छः प्रत्ययस्य स्थाने इ आदेशः। आयने ये नीयः फडघषघादीनां प्रत्ययादीनाम् इति सूत्रेण छ इत्येतस्य स्थाने इ आदेशे कृते नासदीयं पदं सिद्ध्यति। प्राञ्जलभावैः परिपूर्णमेतत् सूक्तं ऋषीणाम् आध्यात्मिकचिन्तनधारायाः निश्चितरूपेण परिचायकं वर्तते। नासदीयसूक्ते सृष्टेः मूलतत्त्वं गूढरहस्यं च वर्ण्यते। सृष्टिरचनादृशो महद्गभीरविषयो ऋषेः चिन्तने कथं प्रस्फुटो भवति एष विषयः नासदीयसूक्ते वयं द्रष्टुं शक्नुमः। गहनभावाकाशे ऋषेः मेधा कीदृक् अबाधं विचरति एतत् नासदीयसूक्ते उत्तमतया दृश्यते। नासदीयसूक्ते सप्तमन्त्राः सन्ति। सूक्ते सृष्टित्पत्तिसम्बन्धिनी विचारणा सूक्ष्मतया क्रियते। अतएव एतत् सूक्तं सृष्टिसूक्तं सृष्ट्युत्पत्तिसूक्तम् इति कथ्यते। अस्मिन् सूक्ते प्रथममन्त्रे ऋषि कथयति न सदासीन्नो सदा आसीत् तदानीन्नासीद्रजो नो व्योमापरो यत्
किमावरीवः कुहकस्य शर्मण्णम्भः किमा आसीत् गहनं गभीरम्। अर्थात सृष्टेः पूर्वः प्रलयावस्थायां नामरूपविहीनम् असत्तत्वमपि नासीत्, न च नामरूपात्मकं सत् एव अस्तित्वे आसीत्। तस्मिन् काले न च अन्तरिक्षमासीत्, नैव लोकाः आसन्, न भोक्तृभोग्यस्य सत्ता आसीत्। तस्मिन् समये जलतत्त्वमपि नासीत्। न मृत्युरा आसीदमृतन्न तर्हि न रात्र्या न आसीत् प्रकेतः आनीदवातं स्वधया तदेकं तस्माद्धान्यन्न परः किञ्चनास। न मृत्युः आसीत्, तस्याम् अवस्थायां न मृत्युः आसीत्, न अमरत्वमासीत्, न रात्रिः आसीत्, न दिवसः आसीत्, न सृष्टेः अभिव्यञ्जकः कश्चन चिह्नः आसीत्। प्रकेतः इत्यस्य अर्थः चिह्नः वर्तते मन्त्रेऽस्मिन्। केवलम् एकमेव तत्त्वमासीत्, यः वायुं विनापि स्वीया ऊर्जया श्वसिति स्म। तदतिरिक्तं न किमपि आसीत्। सृष्टेः पूर्वं प्रलयावस्थायां तम एव सर्वत्र आच्छन्नमासीत्। तस्याम् अवस्थायां नामरूपादिविशेषताभ्यः परे किमपि एकं दुर्जेयं तत्त्वमासीत्, यत् सृष्टिसर्जनायाः सङ्कल्पस्य महिमा स्वयमेव आविरभूत्। सृष्टेः पूर्वावस्थायां तस्य परब्रह्मणः परमात्मनः मनसि सृजनभावना समुदयि। तस्य एव परिणतिः सृष्टेः जडचेतन असङ्ख्याकारेषु अभवत्। एतदेव सृष्टेः तन्तुप्रसारः सृष्टिविस्तारः वर्तते। ऋषिः कथयति, सृष्टेः पूर्वं प्रलयावस्थायां यदा नामरूपात्मिका सत्ता एव नासीत्, तदा यथार्थरूपं कः विजानाति। विविधरूपा एषा सृष्टिः कुतः अभवत्, सृष्टेः रचना कुतः अभवत्, एतत् देवाः अपि वक्तुं नहि शक्नुवन्ति, यतोहि सृष्टिरचनायाः अनन्तरमेव देवानां प्रादुर्भावः अभवत्। विविधरूपा एषा सृष्टिः उपादानभूतेन परमात्मना एव उद्बभूव। तां कः धारयति, अन्यथा एतद् धारयितुं कः समर्थः वर्तते इति प्रश्ने कृते कथ्यते, परमात्मातिरिक्तः न कश्चन अपि एतां सृष्टिं धारयितुं समर्थः। नासदीयसूक्ते त्रयो भागाः प्राप्यन्ते। त्रयो भागाः सन्ति। प्रथमे सृष्टेः पूर्वस्थिते वर्णनमस्ति। तस्याम् अवस्थायां सत् असत् मृत्युः अमरत्वं दिवा रात्रिः देवाः मनुष्याः न किमपि आसीत्। अन्तरिक्षं नैवासीत्, न च आकाशाः, न च लोकाः, न जलमासीत्, न कश्चिन् भोक्ता आसीत्, न किमपि भोग्यमासीत्। सर्वत्र अन्धकारः एव आसीत्, सर्वत्र तमः प्रसृतमासीत्। तस्मिन् काले तु केवलम् एकम् एव तत्त्वमासीत्, यस्य वर्णनम् अस्य वामेयसूक्ते ऋषिः करोति। एकं सद्बहुधा विप्रा बहुधा वदन्ति। तत्तत्त्वम् अस्तित्वे आसीत्, यः प्राणं विनापि प्राणिति स्म। द्वितीयभागे कथ्यते, नामरूपविहीना एकमात्र सत्ता आसीत्, तस्या एव महिम्ना संसाररूपी कार्यप्रपञ्चस्य रचना अभूत्, कार्यप्रपञ्चस्य प्रादुर्भावः अभवत्। अस्यां परमसत्तायां सृसृक्षाभावः उदभवत्। यदा तदा चर अचररूपा निखिला सृष्टिः आकारमगृह्णात्। तृतीयभागे सृष्टेः दुर्जयतायाः विवरणनं निरूपणं क्रियते। सकलब्रह्माण्डे नास्ति कश्चन यः वक्तुं शक्यते कि सृष्टिः कदा उद्भवत्। सामर्थ्यवन्तः देवाः अपि नैव वक्तुं शक्नुवन्ति, यतोहि सृष्टेः निर्माणानन्तरम् उद्भवानन्तरमेव देवानां प्रादुर्भावः अभवत्। संसारसृष्टेः परमं गूढं रहस्यं यः कोऽपि विजानाति, तस्य यः कोऽपि विज्ञाता वर्तते, सः अस्य अखिलसृष्टेः अध्यक्षः अधिष्ठाता वर्तते। एतदतिरिक्तम् इदं गूढं तत्त्वं न कश्चन जानाति। नासदीयसूक्ते ऋषि सृष्टिसर्जनायाः गुह्यतमं गभीरं रहस्यं निरूपयति। अस्मत्कृते एतद् गौरवास्पदं। दर्शनस्यास्य
अतिशयगूढसिद्धान्तस्य विवेचनं सर्वप्रथमं याज्ञवल्क्य वसिष्ठ जनक व्यास शङ्कराचार्य प्रभृतिभिः महाविभूतिभिः कृतः। एतेषां समेषां महाविभूतीनां जन्म भारतवर्षे भारतभूमौ अभवत्। एतदपि अस्मत्कृते गौरवास्पदम्। ऋग्वेदस्य नासदीयसूक्तस्य गणना विश्वस्य शिखरसाहित्ये अभवत्। जगत्सर्जनायाः रहस्यमुद्घाटयति नासदीयसूक्तमिदम्। एतस्याः भावनायाः विश्वस्य केनचन मनीषिणा केनचन अपि कविना नासदीयसूक्तैः अधिका गभीरा प्रशस्ता काव्यकृतिः अद्यपर्यन्तं नैव अक्रियत अरच्यत। एतत् स्वस्मिन्नेव स्वीयम् औत्कर्ष्यं सन्दिशति। दर्शनकवितयोः उच्चतमकल्पनायाः अभिव्यक्तिः सूक्तेऽस्मिन् प्राप्यते। सूक्तमेतत् आध्यात्मिकधरातले विश्वब्रह्माण्डस्य एकतायाः भावना स्पष्टतया अभिव्यनक्ति। विश्वे एकमात्रः सर्वोपरि सर्जकः नियामकः सः परमात्मा एव वर्तते। एतत् सूक्तेऽस्मिन् स्पष्टतया सङ्केतः क्रियते। नासदीयसूक्तस्यास्य एव विचारबीजस्य पल्लवनं विकसनं च अग्रे गत्वा अद्वैतवेदान्तदर्शने भवति। भारतीयसंस्कृतौ एषा धारणा मान्यता बद्धमूला वर्तते। विश्वब्रह्माण्डे एका एव सर्वोत्तमा सत्ता अस्ति, यस्याः नाम रूप किमपि नास्ति, न तस्य प्रतिमा अस्ति, यस्य नाम महद्विषः। नासदीयसूक्ते अस्य सत्यस्य अभिव्यक्तिः वर्तते। धन्यवादाः, सादरं नमांसि।